ओम श्री गुरुभ्यो नमः हरिः ओम ओम कन्या आवारवायते सोममपि श्रुता विदत अस्तंभरन्त्यब्रवीदिन्द्र आयसुनवैत्वा शक्रायसुनवैत्वा असौ य एष वीरको गृहं गृहं विचाकशत इमं जम्भसुतं पिबधानावन्तं करम्भिणमपूपवन्तमुक्थिनम् आचनत्वा आचिकित्सामोधिचनत्वा नेमसे शनैरिव शनकैरिवेन्द्रा आयेन्दो परिस्रवा कुविच्छकत् कुवित्करत् कुविन्नो वस्य सस्करत् कुवित्पतिद्विषो यतिरिन्द्रेण सङ्गमा आमहै इमानि त्रीणि विष्टपातानि इन्द्रविरो ओहया शिरस्ततस्योर्वरामादिदं म उपोदरे असौ च या न उर्वरादिमां तन्वा अम्मम अथो ततस्य यच्छिरः सर्वातारो मशाकृधि खेरथस्य खेन सहके युगस्य शतक्रतो अपालामिन्द्रत्विष्पूत्व्यकृणोः सूर्यत्वचम् ॐ शान्तिः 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 हरिः ॐ।